अथ श्री विष्णु सहस्रनाम स्तोत्रम्। अस्य श्रवणमात्रेण जन्म संसार बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु
जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कं कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु
जन्म संसारे बन्धनात् अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात् अस्य श्रवणमात्रेण जन्म संसारे बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभिष्णवे। नमः नमस्ते भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभिष्णवे। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कम् अर्चन्तः प्राप्नुयुर्मानवाः शुभाम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपनमुच्यते जन्तु जन्म संसारे बन्धनात्। श्रीविष्णुसहस्रनामस्तोत्रम् सम्पूर्णम्।